न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यत्तु कर्मफलत्यागी त्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्माणि अशेषतः। यः तु कर्मफलत्यागी सः त्यागी इति अभिधीयते। न हि देहभृता शक्यं, न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः, त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी, यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते, सत्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः, न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते, यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः, यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः, यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते।